इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। अयं द्वितीयः श्लोकः। अस्मिन् श्लोके भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञः अक्षरः एव च इत्येवं त्रयोदश पदानि वर्तन्ते। तत्र आदौ भूतात्मा इति नाम। भूतः आत्मा यस्य सः भूतात्मा इति बहुव्रीहि समासः वक्तव्यः। अथवा पूतश्च असौ आत्मा पूतात्मा इति कर्मधारय समासो वा वक्तव्यः। पूतः इत्यस्य परिशुद्धः इत्यर्थः। पूञ् पवने इति धातुः। पावनम् इत्युक्ते शोधकं शोधनम् इत्यर्थः। अतः पूतः नाम शुद्धः शुद्धः इत्यर्थः। पूतः आत्मा यस्य सः इति यदा उच्यते तदा आत्मा इत्यस्य स्वरूपम् इत्यर्थः। एवञ्च यस्य स्वरूपं शुद्धं भवति निर्गुणं भवति तादृशः अयं भगवान् इत्यर्थे पूतात्मा इति प्रयोक्तुं शक्यते। अथवा पूतश्चासौ आत्मा पूतात्मा पूतश्चासौ आत्मा च पूतात्मा इति वा वक्तुं शक्यते। अर्थस्तु समानः। पूतात्मा परमात्मा च इति परमात्मा इति द्वितीयं नाम। परमश्चासौ आत्मा च परमात्मा इति कर्मधारय समासः। परमश्चासौ आत्मा परमो नाम उत्कृष्टः अस्य जगतः सृष्टिस्थितिलयकारणीभूतः इति कृत्वा सर्वापेक्षया उत्कृष्टः अयं भगवान् एव भवति इति कृत्वा परमात्मा इति शब्देन भगवान् उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः इति गीतायां प्रसिद्धम्। भूतात्मा परमात्मा च इत्यत्र च शब्दः केवलं पादपूरणार्थः। अनन्तरं मुक्तानां परमा गतिः इत्यस्ति। एतत् पदत्रयं मिलित्वा एकं नाम मुक्तानां परमागतिः अयं भगवान्। मुक्तानां ये मोक्षं प्राप्तवन्तः संसारं परित्यज्य केवल आत्मभावेन तिष्ठन्ति मुक्ताः पुरुषाः ये भवन्ति तेषां मुक्तानां परमा गतिः आत्यन्तिकी गतिः। गतिः नाम गम्यते इति गतिः प्राप्तिस्थानम् इत्यर्थः। तत्र वेदान्तशास्त्ररीत्या मुक्तिः परमामुक्तिस्तु परमात्मचैतन्ये अभेदेन स्थितिः परमात्मचैतन्याभेदेन स्थितिः परमामुक्तिः इत्युच्यते। अथवा ब्रह्मलोकप्राप्तिरपि गौणीमुक्तिः इत्युच्यते। ब्रह्मलोके अथवा वैकुण्ठलोके भगवतः सगुणमूर्तिः श्रीमन्नारायणमूर्तिः साक्षात्क्रियते इति कृत्वा मुक्तानां परमागतिः इति एवमपि अर्थो वक्तुं शक्यते। एवञ्च द्वेधापि भगवान् सगुणरूपेण वा भवतु निर्गुणरूपेण वा भवतु उभयथापि मुक्तानां परमागतिर्भवति इति कृत्वा मुक्तानां परमागतिः इति नाम प्रयुक्तम्। अनन्तरं चतुर्थं नाम
अव्ययः इति। अव्ययः इत्यत्र न व्येति न व्येति नश्यति इत्यव्ययः, न व्येति इत्यव्ययः इति व्युत्पत्तिः वक्तव्या। व्येति इत्युक्ते नश्यति इत्यर्थः, एवञ्च नाशरहितः इति लभ्यते। न व्येति, व्ययं न प्राप्नोति, नाशं न प्राप्नोति यः भगवान् सः अव्ययः इत्युच्यते। अव्ययः पुरुषः, पुरुषः इति पञ्चमं नाम। तत्र पुरिशेते इति पुरुषः इत्येका व्युत्पत्तिः प्रसिद्धा वर्तते। पूः पुरौ पुरः इत्येवं पूः इति शरीरस्य वाचकः शब्दः। पूः नाम शरीरम् इत्यर्थः। शरीरे शेते, शरीरे विद्यमानः आत्मा इत्यर्थे पुरुषशब्दः प्रसिद्धः वर्तते। परन्तु सा निरुक्तिः व्याकरणशास्त्रसम्मता न स्यादिति भाति। अतः पुरुशब्दः पुरुषु विशति, पुरुषु सीदति, पुरुषु विशति इति न, पुरुषु सीदति इति पुरुषः इति विग्रहो वक्तव्यः। पुरुधातोः पुरुशब्दः निष्पादनीयः। पुरुः, पुरु पुरवः, पुरुषु, पुरुषु इत्युक्ते बहुषु इत्यर्थः। बहुषु सीदति, बहुषु सीदति इत्यर्थे बहुषु निवसति, बहुषु निवसति, सर्वत्र विद्यमानः इत्येव अर्थः। अर्थे कोऽपि विशेषो नास्ति, परन्तु पुरुषु निवसति, पुरुषु सीदति इति पुरुषः। अथवा पुरूणि सनोति इति पुरुषः। पुरूणि बहूनि फलानि ददाति, सनोति इत्युक्ते ददाति, पुरूणि बहूनि ददाति इति पुरुषः। अथवा पुरूणि त्यति, पुरूणि त्यति इति पुरुषः। त्यति इत्युक्ते नाशयति इत्यर्थः। तथा च अनेकधा अर्थः वक्तुं शक्यते। पुरुषु सीदति इति वा, पुरूणि सनोति इति वा, पुरूणि त्यति इति वा पुरुषः। अर्थः कः भवति? यः भगवान् बहुषु विद्यमानः अथवा बहूनां फलानां दाता अथवा बहूनां भुवनानां संहारकः इत्याद्यर्थः पुरुषशब्दस्य लभ्यते। अनन्तरं साक्षी इति अग्रिमं नाम, पञ्चमं नाम। अत्र तु साक्षात् इति एकम् अव्ययं, प्रत्यक्षम् इत्यर्थे अव्ययं भवति। अव्यवधानेन सर्वं पश्यति। तत्र इनि प्रत्ययः, साक्षात् द्रष्टरि संज्ञायाम् इति पाणिनीयसूत्रेण इनि प्रत्ययो विधीयते। साक्षादेव सर्वं पश्यति इति भगवतः नामधेयं। भगवान् उदासीनो भूत्वा सर्वं पश्यति, सर्वज्ञः इति वदामः किल, तदेव सर्वज्ञः इत्यर्थे सर्वसाक्षी। अतः साक्षी इति शब्दः लभ्यते। क्षेत्रज्ञः इति षष्ठं नाम। क्षेत्रं जानाति इति क्षेत्रज्ञः। क्षिक्षये इति धातुः। क्षयति, नश्यति इति क्षेत्रं। क्षिक्षये इति धातोः, क्षि धातोः ष्ट्रन् प्रत्यये क्षेत्रम् इति शब्दः लभ्यते। शरीरम् इत्यर्थः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते, एतद् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः इति गीतायाम्। एवञ्च क्षेत्रज्ञो नाम वस्तुगत्या जीवात्मा इत्यर्थः। तर्हि अत्र जीवात्मा इत्यर्थे प्रसिद्धं क्षेत्रज्ञपदं परमात्मनि प्रयुज्यते इति कृत्वा जीवात्मपरमात्मनोः ऐक्यम् अत्र सूच्यते इति अस्माभिः वक्तव्यं भवति। अथवा अक्षरशब्देन अग्रे परमात्मा उच्यते।
क्षेत्रज्ञोऽक्षरः इति एकं नामधेयम् इति स्वीकृत्य क्षेत्रज्ञाभिन्नः परमात्मा इति वा वक्तव्यम् इति भाष्यकारैः उच्यते। अग्रिमशब्दः भवति अक्षरः इति। क्षेत्रज्ञोऽक्षरः, क्षरो नाम विनाशशाली इत्यर्थः। क्षरति इति क्षरः, नश्वरः। क्षरसञ्चलने इति धातुः। क्षरति इति क्षरः। क्षरादन्यः अक्षरः। यस्य विनाशो नास्ति सः अक्षरः इति शब्देन उच्यते। अथवा अश्नुते इत्यक्षरः, व्याप्नोति इत्यर्थः। अशुव्याप्तौ इति धातुः। अशुव्याप्तौ इति धातुरस्ति, तस्मात् धातोः सकाशात् अक्षरशब्दः लभ्यते। एवञ्च सर्वव्यापकः इत्यर्थेपि अक्षरः इति परमात्मनः नाम भवति। एव च इत्यादि शब्दाः पादपूरणार्थाः इति वक्तुं शक्यन्ते। अथवा क्षेत्रज्ञः अक्षर एव इत्येवं जीवब्रह्मणोः ऐक्यं सूचयितुम् इमानि पदानि प्रयुज्यन्ते इति वेदान्तसिद्धान्तं मनसि निधाय भाष्यकाराः व्याख्यानं कुर्वन्ति। इत्थञ्च अनेन द्वितीयेन श्लोकेन 7 नामानि सङ्गृह्यन्ते। चतुर्थ्यन्तप्रयोगस्तु भूतात्मने नमः, परमात्मने नमः, मुक्तानां परमायै गतये नमः, अथवा मुक्तानां परमायै गत्यै नमः। गत्यै इति वा गतये इति वा द्वेधा प्रयोक्तुं शक्यते। मुक्तानां परमायै गत्यै नमः अथवा गतये नमः। अव्ययाय नमः, पुरुषाय नमः, साक्षिणे नमः, क्षेत्रज्ञाय नमः, अक्षराय नमः। क्षेत्रज्ञः अक्षरः इत्येतद्द्वयं मिलित्वा एकं नाम इति पक्षे क्षेत्रज्ञायाक्षराय नमः, क्षेत्रज्ञाय अक्षराय नमः इति प्रयोक्तव्यम्।